विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षो द्विजप्रियः अग्निगर्वच्छिदीन्द्रश्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरीप्रियः सर्वात्मक सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्थितपदाम्बुजः पाशाङ्कुशधरोश्चण्डो गुणातीतो निरञ्जनः अकल्मषः स्वयं सिद्धार्थितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गरीचक्रीक्षुचापधृत् श्रीदोजवुत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेदजटिलः कलिकल्मषनाशनः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्य भक्तवाञ्छितदायकः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्माद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रणीधीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग हेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायीमूषकवाहनः पृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नामं विघ्नेश्वरं विभुम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो
गौरीपुत्रो गणेश्वरः स्कन्दाग्रजो व्ययः पूतो दक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रस्त्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः शर्वरीप्रियः सर्वात्मक सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निलोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः पाशाङ्कुशधरोश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गरीचक्रीक्षुचापधृत् श्रीदोजवुत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेदजटिलः कलिकल्मषनाशनः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्य भक्तवाञ्छितदायकः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्माद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रणीधीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग हेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायीमूषकवाहनः पृष्ठस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नामं विघ्नेश्वरं विभुम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः
स्कन्दाग्रजो व्ययः पूतो दक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रस्त्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरीप्रियः सर्वात्मक सृष्टिकर्ता देवो नेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निगोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः पाशाङ्कुशधरोश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गरीचक्रीक्षुचापधृत् श्रीदोजवुत्पलकरः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेदजटिलः कलिकल्मषनाशनः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्य भक्तवाञ्छितदायकः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्माद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रणीधीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग खेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायीमूषकवाहनः पृष्ठस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नामं विघ्नेश्वरं विभुम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते। विनायको विघ्नराजो गौरीपुत्रो गणेश्वरः
स्कन्दाग्रजो व्ययः पूतो दक्षो द्विजप्रियः अग्निगर्भच्छिदीन्द्रस्त्रीपदो वाणीप्रदो व्ययः सर्वसिद्धिप्रदः सर्वतनयः सर्वरीप्रियः सर्वात्मकसृष्टिकर्ता देवोऽनेकार्चितः शिवः शुद्धो बुद्धिप्रियः शान्तो ब्रह्मचारी गजाननः द्वैमात्रेयो मुनिस्तुत्यो भक्तविघ्नविनाशनः एकदन्तश्चतुर्बाहुश्चतुरशक्तिसंयुतः लम्बोदरशूर्पकर्णो हरिर्ब्रह्मविदुत्तमः कालो ग्रहपतिः कामी सोमसूर्याग्निगोचनः पाशाङ्कुशधरश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः पाशाङ्कुशधरोश्चण्डो गुणातीतो निरञ्जनः अकल्मषस्वयं सिद्धार्थितपदाम्बुजः बीजपूरफलासक्तो वरदः शाश्वतकृती द्विजप्रियो वीतभयो गदीचक्रीक्षुचापधृत् श्रीदोजवुत्पलकर्ः श्रीपतिः स्तुतिहर्षितः कुलाद्रिभेदजटिलः कलिकल्मषनाशनः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्य भक्तवाञ्छितदायकः चन्द्रचूडामणिकान्तः पापहारी समाहितः आश्रितश्रीकरसौम्यो भक्तवाञ्छितदायकः शान्तः कैवल्यसुखदः सच्चिदानन्दविग्रहः ज्ञानी दयायुतो दान्तो ब्रह्माद्वेषविवर्जितः प्रमत्तदैत्यभयदः श्रीकण्ठो विबुधेश्वरः रमार्चितो विधिर्नाग राजयज्ञोपवीतवान् स्थूलकण्ठः स्वयं कर्ता सामघोषप्रियः परः स्थूलतुण्डो ग्रणीधीरो वागीशसिद्धिदायकः दूर्वाबिल्वप्रियो व्यक्त मूर्तिरद्भुतमूर्तिमान् शैलेन्द्रतनुजोत्सङ्ग हेलनोत्सुकमानसः स्वलावण्यसुधासारो जितमन्मथविग्रहः समस्तजगदाधारो मायीमूषकवाहनः पृष्टस्तुष्टः प्रसन्नात्मा सर्वसिद्धिप्रदायकः अष्टोत्तरशतेनैवं नामं विघ्नेश्वरं विभुम् तुष्टावशङ्करः पुत्रं त्रिपुरं हन्तुमुद्यतः यः पूजयेदनेनैव भक्त्या सिद्धिविनायकम् दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते दूर्वादलैः बिल्वपत्रैः पुष्पैर्वा चन्दनाक्षतैः सर्वान् कामान् अवाप्नोति सर्वविघ्नैः प्रमुच्यते इति श्री विघ्नेश्वर अष्टोत्तरशतनामस्तोत्रम् सम्पूर्णम्।